वाचो वेगम मनस क्रोध वेगम जिह्वा वेगम उदरोपस्थ वेगम एतान वेगान यो विषहेत धीरः सर्वामपि मां पृथिवीं सशेषात्। अत्याहार प्रयासश्च प्रजल्पो नियमाग्रहः जनसंगश्च लौल्यं च षड्भिर्भक्ति विनक्षति उत्साहान्निश्चया धैर्यात्तत्कर्म प्रवर्तनात् संगत्यागात् सतो वृत्ते षड्भिर्भक्ति प्रसिद्ध्यति। ददाति प्रतिगृह्णाति गुह्यमाख्याति पृच्छति भुङ्क्ते भोजयते चैव षड्विधं प्रीतिलक्षणम्। कृष्णेति यस्य गिरितं मनसा द्रियेता दीक्षास्ति चेत् प्रणतभिश्च भजन्तमीशम्। शुश्रूषया भजनविज्ञमनन्यमन्य निन्दादिशून्यहृदमीप्सितसङ्गलब्ध्या दृष्टेः स्वभावजनितैर्वपुषश्च दोषैर्नाप्राकृतत्वमिह भक्त जनस्य पश्येद् गङ्गाम्भसां न खलु बुद्बुदफेन पङ्कैर्ब्रह्मद्रवत्रमपगच्छति नीर्धर्मैः। स्यात् कृष्णनामचरितादिशताप्यविद्यापीतोपतप्तरसनस्य न रोचिकानु किन्त्वादरादनुनिदं खलु सैव जुष्टा स्वाद्विक्रमाद्भवति तद्गदमूलहन्त्री। तन्नामरूपचरितादिसुकीर्तनानुस्मृत्योः क्रमेण रसनामनसि नियोज्य तिष्ठन् व्रजे तदनुरागिजनानुगामि कालं नयेदखिलमित्युपदेशसारम्। वैकुण्ठाज जनितवरो मधुपुरी तत्रापि रासोऽसवाद् वृन्दारण्यमुदारपाणिरमणा तत्रापि गोवर्धनः राधाकुण्डमिहापि गोकुलपतेः प्रेमामृतप्लावनात् कुर्यादस्य विराजतो गिरितटे सेवां विवेकिना कः। कर्मेभ्यः परितो हरे प्रियतया व्यक्तिर्ययुर्ज्ञानिनस्तेभ्यो ज्ञानविमुक्तभक्तिपरमाः प्रेमैकनिष्ठास्ततः तेभ्योस्ताः पशुपालपङ्कजदृशस्ताभ्योऽपि साराधिका पृष्टा तद्विदीयं तदीयसरसी तां नाश्रयेत कः कृतिः। कृष्णस्य उच्चैः प्रणयवसतिः प्रियसिभ्योऽपि राधा कुण्डं चास्या मुनिभिरभितस्ताभिदृगे विधायै यत्प्रेष्टैरप्लं सुलभं किं पुनर्भक्तिभाजां तत्प्रेमिदं सकृदपि सरः स्नातुराविष्करोति।